शशिरेखा च गगनरेखा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवराभीतिधरा अरुणविग्रहाः पाशाङ्कुशवराभीतिधरा अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् मुक्तासालादग्रभागे महामारकतोपरः मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्था देवताः शृणुः षट्कोणमत्र विस्तीर्णं कोणस्था देवताः शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीतिदण्डायुधधरः परः कुण्डिकाक्षगुणाभीतिदण्डायुधधरः परः